उमा स्वाति विरचितं तत्पार्थसूत्रम् अथ प्रथमोऽध्यायः। सम्यक् दर्शनज्ञानचारित्राणि मोक्षमार्गः। तत्पार्थश्रद्धानं सम्यक् दर्शनम् तन्निसर्गादधिगमात्वा जीवा जीवास्रवबन्धसंवर निर्जरा मोक्षास्तत्त्वम् नाम स्थापना द्रव्यभावतस्तन्न्यासः प्रमाणनयैरधिगमः निर्देशस्वामित्वसाधनाधिकरणस्थितिविधानतः सत्सङ्ख्याक्षेत्रस्पर्शनकालान्तरभावाल्पबहुत्वैश्च मतिश्रुतावधिमनः पर्याय केवलानि ज्ञानम् तत्प्रमाणे आद्ये परोक्षम् प्रत्यक्षमन्यत् मतिः स्मृतिः संज्ञा चिन्ता विनिबोध इत्यनर्थान्तरम् तदिन्द्रियानिन्द्रियनिमित्तम् अग्रहेहावायधारणाः बहुविधक्षिप्रा निश्रिता सन्दिग्धध्रुवाणामसेतराणाम् अर्थस्य व्यञ्जनस्यावग्रहः न चक्षुरनिन्द्रियाभ्याम् श्रुतं मतिपूर्वकं द्व्यनेकद्वादशभेदम् द्विविधोऽवधिः भवप्रत्ययो नारकदेवानां क्षयोपशमनिमित्तः षट्विकल्पः शेषाणाम् ऋजुविपुलमती मनः पर्यायः विशुद्धप्रतिपादाभ्यां तद्विशेषः विशुद्धिक्षेत्रस्वामी विषयेभ्यो अवधिमनः पर्याययोः मतिश्रुतयोर्निबन्धः सर्वद्रव्येष्व सर्वपर्यायेषु रूपीष्ववदेः तदनन्तभागे मनः पर्यायस्य सर्वद्रव्यपर्यायेषु केवलस्य एकादीनि भाज्यानि युगपदेकस्मिन्ना चतुर्भ्यः मतिश्रुतावधयो विपर्ययश्च तदसतोर्विशेषादि अत्रिच्छोपदत्तेरुन्मत्वत् नैगमसंग्रह व्यवहारर्जुसूत्रशब्दान्वयः आद्यशब्दौ द्वित्रिभेदौ इति प्रथमोऽध्यायः।